शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। हरिः ओम्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। सच्चिदानन्दरूपाय कृष्णाय कृष्णकारिणे नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे कृष्णद्वैपायनं व्यासं सर्वलोकहितैरतं वेदान्तभास्करं वन्दे समाधिनिलयं मुनिं। सहस्रमूर्तेः पुरुषोत्तमस्य सहस्रनेत्राननपादबाहो सहस्रनाम्नां श्रवणं प्रशस्तं निर्मुच्यते जन्मजरादिशान्त्यै। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः पुनरेवाज्ञभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वा वेदं परायणं सुवन्तं पङ्कमर्चन्तः प्राप्नुयुर्वा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीकृष्ण उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषस्तततोऽर्थितः तमेव चाचयं नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् सुवर्णमस्सञ्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं सुखं नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो निकटमो मतः यद्भक्त्या पुण्डरीकाक्षं सवैरच्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः
वेदव्यासो महामुनिः छन्दो अनुष्टुप्तधा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुर्निलीनं देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रीति कीलकम् शारङ्गधं वागराधरैश्चश्रम् तथाङ्गवाणि रक्षोभ्यैति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः मृदुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुर्विच्यते श्रीसहस्रनामस्तोत्रजपे विनियोगः पुष्टाभ्यां नमः ॐ शोभनाय तर्जनीभ्यां नमः ॐ देवाय मध्यमाभ्यां नमः ॐ उद्भवाय अनामिकाभ्यां नमः ॐ शोभनाय कनिष्ठिकाभ्यां नमः ॐ देवाय करपृष्ठाभ्यां नमः सुमुखसूक्ष्मज्ञानाय उदयाय नमः सहस्रमूर्धा विश्वात्मा ऐश्वर्याय शिरसे स्वाहा सहस्राब्धिं सप्तजिह्वा शक्तैषिकाय वश त्रिसामा सामगः सामा बलाय कवचायहम् प्रधाङ्गवाणि रक्षोभ्यं तेजसे नेत्राभ्याम् औषध शारङ्गधन्वा गदाधर वीर्याय अस्त्राय वट मृदुः सुदर्शनकाला भूर्भुवस्सुरो दिग्बन्धः श्रीरोदन्वप्रदेशेषु च मणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्तस्फटिकमणिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरगभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादैर्नलिनगलाशङ्कपाणिर्मुकुन्दः भूपालौ यस्य नादैर्विचन्द्रसूर्यौ च नेत्रे कर्णावासास्योद्गौर्मुखमपिदहनो यस्य वासोऽयमग्निः अन्तस्तं यस्य विश्वं सुरनरखगो भूतिगन्धर्वदैत्यैः चित्रं ब्रह्मण्यतेदं त्रिभुवनवंशं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेक्षणं सहारवक्षःसरसोऽमिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषः
पुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्तानुर्भूतादिर्निर्व्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो हरप्रभुः विश्वकर्मा मरुत्स्रष्टा सविस्तरस्वयोर्ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदर्दनः प्रभूतशिरपुत्तामा पवित्रं मङ्गलं वरम् ईशानः प्राणः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादक्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्ववेदा प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः तुषारविरमेयात्मा सर्वयोगविनिश्चितः वसुर्वसुमनः सत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृषकर्णा वृषाकृतिः रुद्रो वंशिरा बभ्रो विश्वयोनिश्रुतिष्ठवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दशः चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुचितः अमीन्द्रः सङ्ग्रहः सतो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अमीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनेकेशवपुः श्रीमान् अमेयात्मा महाधृक् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्बतिः मणिचित्तमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदुःसिंहः सन्दाता सन्धिमांस्यः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषस्वद्विवाचस्पतिरुदारति अग्रणीर्ब्राह्मणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा सम्पृतः सम्प्रवर्तनः अहः संवर्तको वह्निरनिरोधरणीरः सुप्रसादः प्रसन्नात्मा विश्वसृड्विश्वविद्युः सत्कर्ता सत्कृतः साधु जगन्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टशुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाली वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः शिखिविष्टप्रकाशनः ओजस्तेजो द्विधरः प्रकाशात्मा प्रतापनः रुद्रस्वशाक्षरो मन्त्रं चन्द्रांशोर्भास्करज्युतिः अमृतांशुद्भवो भानुः शशिबिन्दुः
सादृश्यो व्यक्तरूपश्च सहस्रचिदनन्दजित् इष्टो विशिष्टशिष्टेष्टा शिखण्डेन वृषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणः प्राणदो वासवानुजः अवाङ्निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलस्य तावत्ता पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरभृत् महाशिरुद्धो रुद्राक्ष्मा महाक्षो गरुडध्वजः अतुलशरभो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोभनो देवः श्रीदत्तः परमेश्वरः कारणं कारणं कर्ता विकर्ता दानो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्टः सुष्ठः पुष्टसुभेक्षणः रामो विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवपृथुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरवोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थानं प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णश्च विष्णो भूधर्मयुगो महामतः नक्षत्रनेमिर्नक्षत्री क्षमक्षामसमीहनः यज्ञयज्ञो महेशश्च क्रतुसत्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुहृदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सरसो ज्ञापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मवृद्धर्मी सरसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमि सत्सस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवकृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमकोमृतः सोमा पुरुषः पुरुषोत्तमः विनयो जय सत्यसन्धो दाशाढः सात्वताम्बतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बोरिगणन्तात्मा महोदधिशयोऽन्तः अजो महायस्वाभाग्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिमतस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण गणगाङ्गदी गुर्यो गवीरो गहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गोचितः कृष्णो दृढसङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गणो
वत्सवक्ष श्रीवास श्रीपति श्रीमताम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्पष्टस्वन्दसदानन्दो नन्द्युज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिश्चिह्न संशयः उदीर्णः सर्वचक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो निकविक्रमः कालनेमि वीरः शौर्यः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहारी कामदेवः कामपालः कामीकान्तप्रदागमः अनिर्देश्य वपुर्विष्णो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मविद्ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्ञो महायज्ञो महाहविः सर्वस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्या पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्बुद्धिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः श्रियामुनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरो दापराजितः विश्वमूर्तिर्महामूर्तिर्दीर्घमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकस्तवकं किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरन्दश्चन्दनाङ्गली वीरः विषमशून्यो हृदाशीलचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो वृषो दिविधरः सर्वसस्सरुदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकः शृङ्गो गदागजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुदन्तुः सन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनिशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महागतो महादत्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुण्डः पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुदर्शितः शत्रुजित्शत्रुदापनः न्यग्रोदोदुम्बरो शस्त्रशानूराङ्गनिषूदनः सहस्राची सप्तजिह्वा सप्तैता सप्तवाहनः अमूर्तिगणगोचिन्त्यो भयकृद्भयनाशनः अनबृहत्तृशस्तूलो गुणनिर्निर्ममो महान् अधृतस्वरुदस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कलितो योगी योगीशः सर्वकामदः आश्रमः शमनक्षामा सुवर्णो वायु
दक्षिणः अरौद्र कुण्डली चक्री विक्रम योगिनशासनः शब्दादिगः शब्दसः शिशिरः शर्वरीधरः अक्रूरपेशलो दक्षो दक्षिणक्षमिलाम्बरः विद्वत्तमो वीतवयः पुण्यः श्रवणकीर्तनः उदारणो दुष्परिहारः